सामानि जगिरे छन्दागुंसि जगिरे तस्मादजायत तस्मादस्वा अजायन्त जेके चोभयादत गावो जगिरे तस्माज्जाता अजावया तं यज्ञं बर्हिः प्रोक्षणपुरखं जातमग्रदा तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरखं व्यनधो कथिता विकल्पयन् मुखं किमस्यासीत् किं बाहो किमोरोपादाौ चेति ॐ ब्राह्मणस्य मुखमासीत् बाहो राजन्यः गतः पुरोतदवशापदिवागुं शूद्रो अजायत चन्द्रमा मनसो जाता दिशोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखात् अग्निरजायत नाभ्या आसीदन्तरिक्षगं शीर्ष्णोद्यौ समवदतः पृथ्वां भूमिरधिसः श्रोत्रान् तथा लोकान् कल्पयन्नः ॐ चतुर्खेण हविका देवा जगिमतन्वतः वसन्तोऽस्य शीतार्जं ग्रीष्मैद्धमः शरदभिः ॐ सप्त